ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। Uttaranga Nyasam. After the Parayanam completes, we have to complete the Uttaranga Nyasam. The Nyasam that we opened in the beginning of the Parayanam needs to be closed. Om Hreem Hridayaya Namaha. ॐ ह्रीं हृदयाय नमः। ॐ ह्रीं हृदयाय नमः। ॐ ह्रीं हृदयाय नमः। Om Cham Shirase Swaha. ॐ चं शिरसे स्वाहा। ॐ चं शिरसे स्वाहा। ॐ चं शिरसे स्वाहा। Om Dim Shikayai Vashat. ॐ डिं शिखायै वषट्। ॐ डिं शिखायै वषट्। ॐ डिं शिखायै वषट्। Om Kam Kavachaya Hum. ॐ कां कवचाय हुम्। ॐ कां कवचाय हुम्। ॐ कां कवचाय हुम्। Om Yaim Netratrayaya Vaushat. ॐ यैं नेत्रत्रयाय वौषट्। ॐ यैं नेत्रत्रयाय वौषट्। ॐ यैं नेत्रत्रयाय वौषट्। Om Hreem Chandikayai Astraya Phat. ॐ ह्रीं चण्डिकायै अस्त्राय फट्। ॐ ह्रीं चण्डिकायै अस्त्राय फट्। ॐ ह्रीं चण्डिकायै अस्त्राय फट्। Om Kadgini Shulini Gora. ॐ खड्गिनी शूलिनी घोरा। ॐ खड्गिनी शूलिनी घोरा। ॐ खड्गिनी शूलिनी घोरा। Gadini Chakrini Tata. गदिनी चक्रिणी तथा। गदिनी चक्रिणी तथा। गदिनी चक्रिणी तथा। Shankini Chapini Bana. शङ्खिनी चापिनी बाण। शङ्खिनी चापिनी बाण। शङ्खिनी चापिनी बाण। Bhushundi Parighayudha. भुषुण्डी परिघायुधा। भुषुण्डी परिघायुधा। भुषुण्डी परिघायुधा। Hridayaya Namaha. हृदयाय नमः। हृदयाय नमः। हृदयाय नमः। Om Shulena Pahino Devi. ॐ शूलेन पाहि नो देवि। ॐ शूलेन पाहि नो देवि। ॐ शूलेन पाहि नो देवि। Pahi Kadgena Chambike. पाहि खड्गेन चाम्बिके। पाहि खड्गेन चाम्बिके। पाहि खड्गेन चाम्बिके। Ghantaswanena Naf Pahi. घण्टास्वनेन नः पाहि। घण्टास्वनेन नः पाहि। घण्टास्वनेन नः पाहि। Chapajyaniswanena Cha. चापज्यानिस्वनेन च। चापज्यानिस्वनेन च। चापज्यानिस्वनेन च। Shirase Swaha. शिरसे स्वाहा। शिरसे स्वाहा। शिरसे स्वाहा। Om Prachyam Raksha Pratichyan Cha. ॐ प्राच्यां रक्ष प्रतीच्यां च। ॐ प्राच्यां रक्ष प्रतीच्यां च। ॐ प्राच्यां रक्ष प्रतीच्यां च। Chandike Raksha Dakshine. चण्डिके रक्ष दक्षिणे। चण्डिके रक्ष दक्षिणे। चण्डिके रक्ष दक्षिणे। Brahmanenatmashulasya. भ्रामणेनात्मशूलस्य। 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 Uttarasyaam Tateshwari. उत्तरस्यां तथेश्वरी। उत्तरस्यां तथेश्वरी। उत्तरस्यां तथेश्वरी। Shikayai Vashat. शिखायै वषट्। शिखायै वषट्। शिखायै वषट्। ॐ सौम्यानि यानि रूपाणि। ॐ सौम्यानि यानि रूपाणि। ॐ सौम्यानि यानि रूपाणि। ॐ सौम्यानि यानि रूपाणि। त्रैलोक्ये विचरन्ति ते। त्रैलोक्ये विचरन्ति ते। त्रैलोक्ये विचरन्ति ते। त्रैलोक्ये विचरन्ति ते। यानि चात्यन्तघोराणि। यानि चात्यन्तघोराणि। यानि चात्यन्तघोराणि। यानि चात्यन्तघोराणि। तैरक्षास्मांस्तथा भुवम्। तैरक्षास्मांस्तथा भुवम्। तैरक्षास्मांस्तथा भुवम्। तैरक्षास्मांस्तथा भुवम्। कवचायहुम्। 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 ॐ खड्गशूलगदादीनि। ॐ खड्गशूलगदादीनि। ॐ खड्गशूलगदादीनि। ॐ खड्गशूलगदादीनि। यानि चास्त्राणि तेऽम्बिके। यानि चास्त्राणि तेऽम्बिके। यानि चास्त्राणि तेऽम्बिके। यानि चास्त्राणि तेऽम्बिके। करपल्लवसङ्गीनि। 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 तैरस्मान् रक्ष सर्वतः। तैरस्मान् रक्ष सर्वतः। तैरस्मान् रक्ष सर्वतः। तैरस्मान् रक्ष सर्वतः। नेत्रत्रयाय वौषट्। नेत्रत्रयाय वौषट्। नेत्रत्रयाय वौषट्। नेत्रत्रयाय वौषट्। ॐ सर्वस्वरूपे सर्वेशे। ॐ सर्वस्वरूपे सर्वेशे। ॐ सर्वस्वरूपे सर्वेशे। ॐ सर्वस्वरूपे सर्वेशे। सर्वशक्तिसमन्विते। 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 भयेभ्यस्त्राहिणो देवि। भयेभ्यस्त्राहिनो देवि। भयेभ्यस्त्राहिनो देवि। भयेभ्यस्त्राहिनो देवि। दुर्गे देवि नमोऽस्तु ते। दुर्गे देवि नमोऽस्तु ते। दुर्गे देवि नमोऽस्तु ते। दुर्गे देवि नमोऽस्तु ते। अस्त्राय पट्। अस्त्राय फट्। अस्त्राय फट्। अस्त्राय फट्। भूर्भुवः सुवरोमिति दिग्विमोकः। भूर्भुवः सुवरोमिति दिग्विमोगः। भूर्भुवः सुवरोमिति दिग्विमोकः। भूर्भुवः सुवरोमिति दिग्विमोकः। ध्यानम्। ध्यानं ध्यानं ध्यानं। विद्युद्दामसमप्रभाम्। विद्युद्दामसमप्रभां। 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 मृगपतिस्कन्दस्थितां भीषणाम्। मृगपतिस्कन्दस्थितां भीषणां। मृगपतिस्कन्दस्थितां भीषणां। मृगपतिस्कन्दस्थितां भीषणां। कन्याभिः करवाळकेटविलसत्। कन्याभिः करवालखेटविलसत्। कन्याभिः करवालखेटविलसत्। कन्याभिः करवालखेटविलसत्। हस्ताभिरासेविताम्। हस्ताभिरासेवितां। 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 हस्तैश्चक्रगदासिकेटविशिखांश्। हस्तैश्चक्रगदासिखेटविशिखांश्। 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 चापं गुणं तर्जनीम्। चापं गुणं तर्जनीं। चापं गुणं तर्जनीं। चापं गुणं तर्जनीं। Bibranam analatmikam. बिभ्राणाम् अनलात्मिकाम् बिभ्राणाम् अनलात्मिकाम् बिभ्राणाम् अनलात्मिकाम् Shashidharam Durgam Trinetram Bhaje. शशिधरां दुर्गां त्रिनेत्रां भजे शशिधरां दुर्गां त्रिनेत्रां भजे शशिधरां दुर्गां त्रिनेत्रां भजे। Lam Prathivyatmane Gandham Kalpayami. लं पृथिव्यात्मने गन्धं कल्पयामि लं पृथिव्यात्मने गन्धं कल्पयामि लं पृथिव्यात्मने गन्धं कल्पयामि। Ham Akashatmane Pushpam Kalpayami. हम् आकाशात्मने पुष्पं कल्पयामि हम् आकाशात्मने पुष्पं कल्पयामि हम् आकाशात्मने पुष्पं कल्पयामि। Yam Vayavatmane Dhupam Kalpayami. यं वायवात्मने धूपं कल्पयामि यं वायवात्मने धूपं कल्पयामि यं वायवात्मने धूपं कल्पयामि। Ram Agnayatmane Deepam Kalpayami. रम् अग्नयात्मने दीपं कल्पयामि रम् अग्नयात्मने दीपं कल्पयामि रम् अग्नयात्मने दीपं कल्पयामि। Vam Amritatmane Amritam Kalpayami. वम् अमृतात्मने अमृतं कल्पयामि वम् अमृतात्मने अमृतं कल्पयामि वम् अमृतात्मने अमृतं कल्पयामि। Sam Sarvatmane Samastopacharan Samarpayami. सं सर्वात्मने समस्तोपचारान् समर्पयामि सं सं सर्वात्मने समस्तोपचारान् समर्पयामि सं सर्वात्मने समस्तोपचारान् समर्पयामि। Om Shri Jagadambarpanamastu. ॐ श्री जगदम्बार्पणमस्तु ॐ श्री जगदम्बार्पणमस्तु ॐ श्री जगदम्बार्पणमस्तु।